हरिः ओम्। भाषापाकः द्वितीयः इत्यस्यद्य एकविंशः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं प्रकरणानाम् आवल्याम् अग्रिमं प्रकरणं सन्धिप्रकरणम् इति। अस्मिन् प्रकरणे आहत्य 4 लेखाः सन्ति। सर्वेपि सरलाः एव। अद्यैव प्रारभ्य अद्यैव अस्य अध्ययनं समापयामः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 35 पाठः विसर्गलोपस्य नियमानां विधानं करोति। तत्र अष्टाध्याय्यां विद्यमानं सन्धिप्रकरणं प्रायेण बहुभिः पठितं स्यात्। अतः अत्र उक्ताः नियमाः, अत्र उक्ताः विशेषाः प्रायेण सर्वैः अपि ज्ञातपूर्वाः एव स्युः। किञ्चित् पुनरावर्तनरूपेणैव पश्यामः। तत्र विसर्गादनन्तरं यदि कर्कषव्यञ्जनम् इत्युक्ते खर् वर्णः विद्यते तर्हि विसर्गस्य विसर्जनीयस्य सः इति सूत्रेण सकारादेशः भवति इति सर्वज्ञातमेव। रामः तिष्ठति। अत्र मूलप्रक्रियायां सु इति प्रत्ययः तस्य ससजुषोरुः इति ऋत्वं तस्य खरवसानयोर्विसर्जनीयः इति विसर्गः तथा च तत्र विसर्जनीयस्य सः इति सूत्रेण सकारादेशे कृते रामस्तिष्ठति इति रूपं भवति। परन्तु अयं खर् वर्णः इत्युक्ते विसर्गाद् अनन्तरं विद्यमानः अयं वर्णः यदि शकारः, षकारः नो चेत् सकारः एतेषु किञ्चन अस्ति इत्युक्ते शर् प्रत्याहारस्थम् अस्ति तर्हि अयं सकारादेशः वाशरी इति अग्रिमेनैव सूत्रेण विकल्प्यते। अतः रामः सहते। अत्रापि मूलरूपेण आदौ सुप्रत्ययः ससजुषोरुः इति ऋत्वं खरवसानयोर्विसर्जनीयः इति विसर्गः तदनन्तरं रामः सहते इति प्राप्ते अग्रे सकारः अस्ति अयं शर्वर्णः अतः अत्र विसर्गस्य विकल्पेन सकारादेशे कृते रामः सहते रामस्सहते इति उभयथा रूपं सिद्ध्यति। अत्र विसर्गस्य सकारादेशः विकल्पेन एव भवति अतः विसर्गघटितं रूपं सकारघटितं रूपम् उभयोः साधुत्वं वर्तते। अस्यापि अपवादरूपेण तत्र तृतीयः कश्चन नियमः वार्तिककारेण पाठितः अस्ति। अत्र यः शर्वर्णः इत्युक्ते श श स इत्यस्माद् अनन्तरम् अव्यवहितरूपेण कर्कषव्यञ्जनं यदि विद्यते कः अर्थः तत्र संयोगः अस्ति टू व्यञ्जनास् consecutively one after the another तत्र प्रथमं व्यञ्जनं तु श श सः इत्येतेषु किञ्चन तस्माद् अनन्तरम् अव्यवहितरूपेण विद्यमानम् अपरं व्यञ्जनं कर्कषव्यञ्जनम् एतादृशं यदि वर्तते तर्हि तत्र वार्तिककारेण किञ्चन वार्तिकं पाठितमस्ति खर् परे शरि विसर्गलोपो वक्तव्यः इति वार्तिकेन विसर्गस्य विकल्पेन लोपः अपि सम्भवति। यथा स्थितिः इति शब्दः अस्ति तत्र आदौ सकारः तस्मादनन्तरम् अव्यवहितरूपेण थ इति कर्कषव्यञ्जनम् अस्यां स्थितौ दुः प्लस् स्थितिः इत्यत्र विसर्गस्य लोपे कृते दुस्थितिः इति रूपं सिद्ध्यति। सो यू डू नॉट प्रोनाउंस अ विसर्ग और अ सकार केवलं दुस्थितिः इत्येव उच्यते नो चेत् तत्र विसर्गस्य सकारादेशः दुस्स्थितिः सकारस्य द्विवारम् उच्चारणं नो चेत् विसर्गस्य स्थाने विसर्गः एव इत्युक्ते कोऽपि आदेशः न भवति दुः स्थिति इत्यपि वक्तुं शक्यते। अनेन प्रकारेण यत्र
आदौ विसर्गः तदनन्तरं स श ष इत्येतेषु एकं व्यञ्जनं तदनन्तरं च कर्कषव्यञ्जनम् एतादृशी स्थितिः विद्यते तत्र आहत्य त्रीणि रूपाणि सम्भवन्ति विसर्गस्य लोपे एकं विसर्गस्य सकारादेशे द्वितीयं विसर्गस्य प्रकृतिभावे तादृशः एव विसर्गः तत्र तिष्ठति किमपि परिवर्तनं न भवति तादृशं तृतीयम् अनेनैव प्रकारेण अत्र कानिचन अन्यानि अपि उदाहरणानि पुस्तके दत्तानि वर्तन्ते मनः स्थितिः इत्यत्रापि आदौ सकारः तस्मादनन्तरं खर्वर्णः थकारः अतः अत्र मनस्थितिः मनस्स्थितिः नो चेत् मनः स्थितिः इति त्रिविधा रूपं सम्भवति एवमेव अन्यानि अपि उदाहरणानि द्रष्टुं शक्यन्ते निः प्लस् स्पृहः तत्रापि प इति खर्वर्णः अस्ति निस्पृहः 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 एवमेव दुः स्पर्शः तत्र दुस्पर्शः दुस्स्पर्शः दुस्पर्शः अनेन प्रकारेण अत्र भिन्नानि रूपाणि भवितुम् अर्हन्ति एतद् अस्मिन् पाठे आदौ उक्तमस्ति तदनन्तरम् अस्यैव वार्तिकस्य विषये कानिचन प्रत्युदाहरणानि अपि उक्तानि सन्ति इत्युक्ते खर्परे शरि विसर्गलोपो वक्तव्यः इति वार्तिकेन विसर्गस्य विकल्पेन कदा लोपः भवति इति चेत् यदि तत्र शर्वर्णात् इत्युक्ते स श स इत्यस्मात् अनन्तरं खर्वर्णः विद्यते तर्हि एव एतादृशः लोपः सम्भवति केवलं तत्र संयोगः अस्ति any two random vyanjanas are sitting together does not allow a lopa by kharpareshari visarga lopo vaktavyaha तत्र कोऽपि संयोगः भवेत् इति न उक्तं विशिष्टरूपेण आदौ स श स तस्मादनन्तरं च खर्वर्णः भवेत् अतः तादृशं नास्ति इत्युक्ते विसर्गादनन्तरं शर्वर्णः तस्मादनन्तरं खर्वर्णः इति नास्ति चेत् विसर्गलोपः न सम्भवति किमुदाहरणं दुः प्लस् स्वप्नम् इत्यत्र यद्यपि तत्र अग्रे आदौ सकारः अस्ति तथापि तस्माद् अनन्तरं विद्यमानः वकारः मृदुव्यञ्जनम् अस्ति खर्वर्णः इत्युक्ते कर्कषव्यञ्जनं नास्ति अतः अत्र अस्य वार्तिकस्य प्रयोगः न भवति तर्हि किं भवति इति चेत् अन्यौ द्वौ पर्यायौ इत्युक्ते विसर्गस्य सकारादेशः विकल्पेन भवति पक्षे विसर्गस्य विसर्गः एव अतः केवलं वाशरी इत्यनेन पाक्षिके विसर्गे नो चेत् पाक्षिके सकारादेशे कृते दुः स्वप्नं नो चेत् दुःस्वप्नम् इति रूपद्वयमेव अत्र सिद्ध्यति तत्र दुःस्वप्नम् इति विसर्गलोपे कृते रूपं न साधनीयम् तदेव अत्र उक्तमस्ति दुःस्वप्न इति शब्दः अनुचितः अत्र वकारः खर्वर्णः नास्ति अन्यानि अपि कानिचन उदाहरणानि पुनः श्लाघनम् तत्र श अस्ति परन्तु तस्मादनन्तरं ल अस्ति ल इति खर्वर्णः नास्ति अतः तत्र विसर्गस्य लोपः न सम्भवति पुनश्लाघनम् इति न वक्तव्यं पुनः श्लाघनं नो चेत् पुनश्श्लाघनम् इति वक्तव्यम् हविः श्रेष्ठः तत्र शकारादनन्तरं विद्यमानः रेफः खर्वर्णः नास्ति अतः अत्र विसर्गलोपः न सम्भवति शिरः स्नानम् अत्रापि विसर्गादनन्तरं सकारः तस्मादनन्तरं मृदुव्यञ्जनम् अतः शिरस्नानम् इति न वक्तव्यं शिरः स्नानं शिरस् स्नानम् इति रूपद्वयमेव भवति एवमेव पयः स्यन्दः इत्यत्र पुनः स्मरणम् अत्रापि पुनः स्मरणं नो चेत् पुनः स्मरणम् इति रूपद्वयमेव पुनस्मरणम् इति वक्तुं न शक्यते अनेन प्रकारेण अत्र अस्मिन् पाठे विसर्गस्य स्थाने सकारः नो चेत् तस्य स्थाने विकल्पेन विसर्गः नो चेत् विशिष्टेषु स्थलेषु विसर्गस्य लोपः तस्य कानिचन उदाहरणानि कानिचन प्रत्युदाहरणानि
इति सर्वम् अस्मिन् पाठे वर्णितम् अस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 35-शततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 36-शततमः पाठः। अस्मिन् पाठे रेफस्य स्थाने उकारादेशः कुत्र भवति अस्मिन् विषये किञ्चित् चिन्तनं कृतम् अस्ति। तत्र पदान्तसकारस्य ससजुषोरुः इत्यनेन नित्यं ऋत्वं भवति इति सर्वैः ज्ञायते। परन्तु एतादृशः पदान्तसकारः यदि ह्रस्व अकारादनन्तरम् आगच्छति, यथा रामस्, बालस्, शिवस्, अनेन प्रकारेण ह्रस्व अकारादनन्तरं यदि पदान्तसकारः विद्यते, तर्हि तस्य आदौ ससजुषोरुः इत्यनेन ऋत्वे कृते अग्रे मृदुव्यञ्जनं यदि विद्यते, वर्गतृतीयः, वर्गचतुर्थः, वर्गपञ्चमः, अन्तस्थः, हकारः अपि इत्येतेषां सर्वेषां मृदुव्यञ्जनमिति संज्ञा भवति। अनेन प्रकारेण अवर्णादनन्तरं विद्यमानस्य पदान्तसकारस्य ऋत्वे कृते तदनन्तरम् अग्रे मृदुव्यञ्जनं विद्यते चेत् तस्य रु इत्यस्य हसि च इत्यनेन उकारादेशः भवति। तदनन्तरं पूर्वं विद्यमानः अकारः तस्मादनन्तरम् इदानीं प्राप्तः उकारः, एतयोः गुण एकादेशे कृते अन्ते ओकारः सिद्ध्यति। सर्वपरिचितानि रूपाणि एतादृशानि शिवो हसति, रामो गच्छति, कृष्णो याति, एतानि सर्वाणि अपि उदाहरणानि। अत्र एतेषु सर्वेषु अपि स्थलेषु आदौ सकारस्य इत्युक्ते पदान्तसकारस्य ऋत्वं तस्य हसि च इत्यनेन उकारादेशः, अकार उकारयोः गुणैकादेशे आद्गुणः इति ओकारः। तत्र अस्मिन् लेखे अस्मिन् सन्दर्भे उक्तानि कानिचन उदाहरणानि अत्र परिगणितानि सन्ति। तत्र मनस् प्लस् रथः इत्यत्र एतदेव भवति। र इति मृदुव्यञ्जनम्, अकारादनन्तरं पदान्तसकारः, तस्य आदौ ऋत्वं भवति। रु इत्यस्य हसि च इति सूत्रेण उत्वं भवति। अकार उकारयोः गुणैकादेशे ओकारादेशे कृते मनोरथः इति सिद्ध्यति। एवमेव मनस्हारिणी, मनोहारिणी, पुल्लिङ्गे अपि मनस्हारिन्, मनोहारिन्, नो चेत् मनोहारी, मनस्रञ्जनं, मनोरञ्जनम् इत्येतानि अन्यानि उदाहरणानि ज्ञेयानि। अत्रापि अग्रे कानिचन प्रत्युदाहरणानि दत्तानि सन्ति। किं नाम प्रत्युदाहरणं? ससुजुषोरुः इति सकारस्य ऋत्वे कृते अग्रे यदि मृदुव्यञ्जनमेव नास्ति, कर्कशव्यञ्जनमस्ति, तर्हि तत्र एतादृशः उकारादेशः न भवति, किञ्च तत्र विसर्गनिर्माणं सम्भवति इति तत्र एतेषु प्रत्युदाहरणेषु अस्माभिः दृश्यते। यदि रु इत्यस्मादनन्तरं मृदुव्यञ्जनं नास्ति, तर्हि तत्र उकारादेशः न भवति, अतः तत्र अग्रे गुण एकादेशः न सम्भवति, अतः तत्र ओकारः न सम्भवति। अतः एतादृशेषु सर्वेषु स्थलेषु ओकारस्य उच्चारणं दोषाय एव इति स्पष्टीकर्तुम् एतानि सर्वाणि प्रत्युदाहरणानि अत्र उक्तानि वर्तन्ते। यथा वयस् प्लस् प्रमाणम्, आदौ सकारस्य ऋत्वे वयरु इति स्थिते तत्र अग्रे मृदुव्यञ्जनं नास्ति, अतः हसि च इति सूत्रमत्र न प्रवर्तते। अतः अत्र अग्रे खरवसानयोर्विसर्जनीयः इति विसर्गादेशे प्राप्ते वयः प्रमाणम् इति एव साधुरूपम्। अग्रे तस्य अन्यानि रूपाणि सम्भवन्ति, परन्तु तस्मिन् विषये अत्र चर्चा न कृता। अत्र किं ज्ञेयं? पकारः मृदुव्यञ्जनं नास्ति, अतः अत्र
उत्वं नो चेत् ओत्वम् इति किमपि न सम्भवति। अतः वयोप्रमाणम् इति संस्कृते अनुचितः शब्दः। प्रायेण प्रान्तीयभाषासु अयं शब्दः प्रयुज्यते, परन्तु संस्कृते एतादृशं रूपं न सिद्ध्यति। अन्यानि अपि कानिचन उदाहरणानि। मनस् प्लस स्थितिः इत्यत्र पुनरेकवारं सकारस्य ऋत्वे कृते अग्रे हश् वर्णः मृदुव्यञ्जनं नास्ति। अतः अत्र उत्वम् ओत्वम् इति किमपि न सम्भवति। पूर्वं यथा पूर्वस्मिन् लेखे अस्माभिः दृष्टम्, अत्र विसर्गः, विसर्गस्य लोपः, विसर्गस्य सकारः इति अन्यानि कार्याणि भवन्ति। अतः अत्र मनः स्थितिः, मनस् स्थितिः, मनस्थितिः इति रूपाणि साधूनि, परन्तु मनोस्थितिः बहुत्र प्रान्तीयभाषासु अयं प्रयोगः दृश्यते, परन्तु मनोस्थितिः इति अत्र अनुचितमेव। अत्र स इति मृदुव्यञ्जनं नास्ति। अयस् प्लस पट्टिका, अनेनैव प्रकारेण पकारः मृदुव्यञ्जनं नास्ति। अतः अयः पट्टिका, अयः पट्टिका इति उभयथा भवति, परन्तु अयो पट्टिका इति न भवति। Something that many of us probably make mistake. नमः सर्वेभ्यः इत्यत्र नमो सर्वेभ्यः इति न भवति, नमः सर्वेभ्यः नो चेत् नमः सर्वेभ्यः इति भवति। मनस् प्लस कामना इत्यत्र सकारस्य ऋत्वे कृते अग्रे विसर्गादेशे कृते मनः कामना, परन्तु मनोकामना इति न भवति। अत्र ककारः मृदुव्यञ्जनं नास्ति। अनेन प्रकारेण अस्मिन् लेखे आदौ सकारस्य ऋत्वे कृते तस्य उकारादेशः कुत्र भवति तस्य कानिचन उदाहरणानि, उकारः कुत्र न भवति तस्य कानिचन अन्यानि उदाहरणानि उक्तानि सन्ति। तत्र अग्रे अस्यैव रेफस्य विषये केचन अन्याः बिन्दवः निर्दिष्टाः उक्ताः वर्तन्ते। यदि ई वर्णात् इत्युक्ते ह्रस्व ईकारात् नो चेत् दीर्घ ईकारात्, अपि च उ वर्णात् ह्रस्व उकारात् नो चेत् दीर्घ उकारादनन्तरं रेफः विद्यते, तस्मादनन्तरं पुनः द्वितीयः रेफः विद्यते। So if you have e or u followed by two refas, one refa and then another refa, अस्यां स्थितौ रोरि इति सूत्रेण प्रथमरेफस्य लोपः भवति। एतादृशे लोपे कृते तस्मात् इत्युक्ते लुप्तरेफात् पूर्वः यः ई वर्णः नो चेत् उ वर्णः तस्य दीर्घः भवति। उदाहरणं निर्गतः रसः यस्मात् सः इत्यत्र बहुव्रीहि समासे कृते निर प्लस रस इति स्थिते किमस्ति? आदौ इकारः, तस्मादनन्तरं रेफः, तस्मादनन्तरं पुनः द्वितीयः रेफः। अत्र आदौ प्रथमरेफस्य लोपः भवति, अतः नि प्लस रस, तदनन्तरम् एतादृशस्य रेफस्य लोपे कृते तस्मात् पूर्वं विद्यमानः ईवर्णः तस्य दीर्घादेशः भवति, अतः नीरस इति रूपं सिद्ध्यति, निरस इति रूपं न प्रयोक्तव्यम्। अनेनैव प्रकारेण निर्गतः रोगः यस्मात् सः, निर प्लस रोगः, नि प्लस रोगः, नीरोगः इति सिद्ध्यति। अस्य सूत्रस्य रोरि इत्यस्य तदा एव प्रयोगः करणीयः यत्र र इत्यस्माद् अनन्तरं र इति वर्तते। तत्र नीरोग इत्यस्य विषये कश्चन अन्यः बिन्दुः अपि पुस्तके तत्र उक्तः अस्ति। निरोगी इति पदं प्रान्तीयभाषासु ह्रस्वनिरोगी नो चेत् दीर्घनिरोगी उभयथा दृश्यते। अतः निरोगी इति पदं प्रान्तीयभाषासु प्राचुर्येण प्रयुक्तं दृश्यते, परन्तु संस्कृते तस्य प्रयोगः न भवति। कथञ्चित् वृत्तिद्वयस्य आधारेण
Remember the Samasa Prakaranam. We talked similar things about Niraparadhi and we tried to prove the correctness somehow by two vrittis. So Kathanchit Vrittidvayena asya sadhutvam vaktum shakyate. Nirgataha rogaha nirogaha nityam nirogaha. So nityam ityasmin arthe tatra ata inithanau iti ini pratyayah. अतः निर्गतः रोगः नीरोगः नित्यं नीरोगः यस्य अस्ति सः नीरोगी इति दीर्घघटितं रूपं ह्रस्वघटितं तु नैव सम्भवति दीर्घघटितं परन्तु तस्य कथञ्चित् समाधानं वक्तुं शक्यते तत्रापि अस्माभिः पूर्वं दृष्टं वृत्तिद्वयस्य आधारेण सामान्यरूपेण प्रयोगः न करणीयः एतादृशाः नीरोगी इति शब्दस्य प्रयोगाः अपि भाषायां न सन्ति शिष्टैः अयं शब्दः प्रयुक्तः न दृश्यते अतः निरोगी नो चेत् नीरोगी इति शब्दः संस्कृते न प्रयोक्तव्यः निर्गतः रोगः यस्मात् सः तत्र नीरोगः इत्येव शब्दः तस्मिन् सन्दर्भे प्रयोक्तव्यः अनेन प्रकारेण अस्मिन् पाठे आदौ सकारस्य ऋत्वे कृते तस्य उकारादेशः कुत्र भवति कुत्र न भवति इति चर्चितमस्ति अनन्तरं च रेफात् परस्य रेफस्य विषये आदिस्तस्य रेफस्य लोपे कृते तस्मात् पूर्वं विद्यमानस्य ईवर्णस्य उवर्णस्य च दीर्घादेशे कृते रूपं सिद्ध्यति इति निर्दिष्टं वर्तते अत्रैव भवतां पुस्तके विद्यमानस्य षट्त्रिंशदधिकशततमस्य पाठस्य अध्ययनं समाप्तम् भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः सप्तत्रिंशदधिकशततमः पाठः अष्टात्रिंशदधिकशततमः च पाठः एतयोः द्वयोः अपि पाठयोः मिलित्वा अध्ययनं कुर्मः एतयोः द्वयोः अपि पाठयोः पररूपसन्धेः विषये तथा च देवालय इति शब्दं स्वीकृत्य अस्मिन् शब्दे कीदृशी सन्धिः वर्तते अस्मिन् विषये शास्त्रचर्चा काचित् कृता वर्तते तत्र आदौ एकं सूत्रं पाठयामि अस्य सूत्रस्य सम्यक् रूपेण अध्ययनं क्रियते चेत् सम्पूर्णः विषयः सरलः भवेत् लघुसिद्धान्तकौमुद्याः सन्धिप्रकरणस्य अध्ययनं यैः कृतं तेषां कृते तत् सर्वं सरलमेव अन्येषां कृते प्रायेण एकं नूतनं सूत्रम् तत्र षष्ठाध्यायस्य प्रथमे पादे ओमाङ्गोश्च इति एकं सूत्रं विद्यते कः अर्थः अस्य सूत्रस्य अवर्णात् अनन्तरं यदि आङ् इति उपसर्गः तत्र विद्यते तर्हि पूर्वपरयोः इत्युक्ते अवर्णः तथा च अग्रे विद्यमानः आङ् इति उपसर्गः एतयोः एकः पररूप एकादेशः भवति पररूप एकादेश इत्युक्ते किम् प्रथमस्य तथा द्वितीयस्य उभयोः स्थाने मिलित्वा द्वितीयम् एव अक्षरं तत्र आगच्छति द्वितीयः एव वर्णः तत्र विद्यते so the first letter kind of gets absorbed inside the second letter it's as if mathematically a plus b is equal to b so प्रथमवर्णः द्वितीयः वर्णः एतयोः सन्धिं कृत्वा तत्र द्वितीयः वर्णः आगच्छति पररूप एकादेशः इति तस्य निर्देशः क्रियते कदा भवति यदा आदौ अवर्णः तदनन्तरं च आङ् इति उपसर्गः यथा शिव एहि इति प्रयोगः अस्ति अत्र वस्तुतः आङ् उपसर्गः कुत्रापि न दृश्यते तथापि एहि इति किमस्ति एहि कम् हियर् आगच्छतु इति अर्थः परन्तु एहि इति किं रूपं तर्हि तत्र आ उपसर्गपूर्वकात् ईण गतौ इत्यस्य तद्रूपमस्ति ईण मीन्स् टु गो तस्य लोट् लकारस्य मध्यमपुरुष एकवचनस्य रूपम् इहि इति भवति तस्मात् पूर्वम् आङ् इति उपसर्गः तत्र गुण एकादेशे कृते एहि इति भवति अतः अत्र शिव प्लस् एहि
इत्यस्यां स्थितौ यदि तत्र ए इति दृश्यते, so any beginner student what they will try to do, अकार एकारयोः तत्र वृद्धि एकादेशे कृते शिवैः इति तत्र प्रायेण रूपनिर्मितिः तेन क्रियेत। परन्तु अत्र वकारोत्तराद् अकाराद् अनन्तरं यद्यपि ए इति दृश्यते इति भासते इति श्रूयते, तथापि तत्र आदौ आ इति सम्मिलितः अस्ति। तत् दृष्ट्वा ओमाङ्गोश्च इति सूत्रं तत्र प्रवर्तते। अतः अत्र किं भवति, ओमाङ्गोश्च इति सूत्रेण पूर्वस्य परस्य च पररूप एकादेशः भवति। अकारस्य एकारस्य च पररूप एकादेशः भवति। So even if you do not hear the ang over there, that ang is there inside a. So all the properties, rules, privileges of ang are also included or passed on to that ekara, and therefore shiva plus ehi ityatra आङ् इत्येव अस्ति इति चिन्तयित्वा तत्र व इत्यस्मादनन्तरं विद्यमानः अकारः तथा च एकारः एतयोः पररूप एकादेशे कृते, सो अ प्लस् ए पररूप इस् ए, सो शिवेहि इति तत्र रूपं सिद्ध्यति। अतः शिव प्लस् एहि इत्यत्र शिवैः इति रूपं न भवति। इट इज नॉट a typical वृद्धि संधि as it appears, परन्तु तत्र शिवेहि इति पररूपं भवति। अन्यद् उदाहरणम् अद्य प्लस् ओङ्खति। अत्र ओङ्खति इति किमस्ति चेत् आङ् उपसर्गः उङ्खति इति रूपम्। उङ्ख इति धातुः, तस्य उङ्खति इति रूपं। तत्र पुनरेकवारम् आ प्लस् उङ्खति गुणैकादेशे कृते ओङ्खति इति भवति। अतः अत्रापि अद्य प्लस् ओङ्खति इत्यत्र यकारोत्तराद् अकाराद् अनन्तरं यद्यपि प्रत्यक्षरूपेण किं दृश्यते, ओकारः दृश्यते, तथापि तत्र आ इति अस्ति, तस्य प्रभावेण तत्र ओमाङ्गोश्च इति सूत्रं प्रवर्तते। अतः अकार ओकारयोः पुनरेकवारं पररूप एकादेशः ओकारः भवति। अद्य प्लस् ओङ्खति, अत्र अद्योङ्खति इति रूपं सिद्ध्यति। इति सर्वम् ओमाङ्गोश्च इति सूत्रस्य विषये। इदानीम् ओमाङ्गोश्च इति सूत्रं स्पष्टरूपेण यदि ज्ञातं, तर्हि एकं तृतीयम् उदाहरणं पश्यामः। देव प्लस् आलय इत्यत्र किमस्ति? आलय इत्यत्र वस्तुतः आङ् इति उपसर्गः वर्तते। आङ् उपसर्गपूर्वात् ली इत्यस्मात् धातोः घ इति कृत् प्रत्यये कृते आलय इति शब्दः सिद्ध्यति। अतः अत्र, so this is in fact even more striking case. पूर्वम् आङ् इत्यस्य तत्र अन्यः सन्धिः कृतः आसीत्. In the previous two examples we never saw ang as a verbatim entity. अत्र किमस्ति, अत्र आङ् इति स्पष्टरूपेण दृश्यते. So this is even a more striking case for ओमाङ्गोश्च। अत्र देव प्लस् आलय इत्यत्र वकारोत्तरादकारात् अनन्तरं प्रत्यक्षरूपेण यः आकारः दृश्यते, तत्र आङ् इति उपसर्गः अस्ति। अतः अत्र ओमाङ्गोश्च इति सूत्रं तत्र भवेत्। अनेन अत्र पररूप एकादेशे कृते अ प्लस् आ, what is the pararupa? The pararupa is a. So अत्र पररूप एकादेशे कृते देवालय इत्येव रूपं भवति, परन्तु पररूप संधिः अयम्। This is not a savarna dirgha, this is a pararupa sandhi. And this is something very striking, very unusual, very discomforting. किमर्थं? सर्वत्र सर्वेषु अपि पुस्तकेषु, invariably everywhere, देवालय इति शब्दः सवर्णदीर्घस्यैव उदाहरणरूपेण पाठ्यते। हिमालय,
कार्यालय, अद्य आगतः, अद्यागतः इत्यत्र सर्वत्रापि एतादृशमेव अस्ति। शास्त्ररूपेण चिन्तयामश्चेत् अत्र सर्वत्र ओमाङ्गोश्च इति पररूपसन्धिः। रूपं तु समानमेव. The difference is not in the form. The difference is in the name of the sandhi. So शास्त्ररूपेण अत्र ओमाङ्गोश्च इति पररूपसन्धिः, परन्तु पुस्तकेषु किं वर्तते? सवर्णदीर्घसन्धिकार्यम्, अकस्सवर्णे दीर्घः इति सूत्रम् अनेन प्रकारेण पुस्तकेषु अत्र स्पष्टीकरणं कृतमस्ति। किमर्थमिति चेत् अत्र सवर्णदीर्घेण पररूपसन्धिकार्येण वा समानमेव रूपं सिद्ध्यति। अतः छात्राणाम् अध्ययनसौलभ्यार्थम् अत्र पररूपसन्धेः स्थाने सवर्णदीर्घः पाठ्यते। सो टेक्निकली स्पीकिंग सवर्णदीर्घस्य किम् उदाहरणम् इति चेत् आङ् उपसर्गः यत्र नास्ति तादृशम् उदाहरणं सवर्णदीर्घस्य उदाहरणम् इति रूपेण वक्तव्यम्। दैत्य प्लस अरि, दैत्यारि, दिस इज सवर्णदीर्घ। अद्य आसीत्, देयर इज नो आङ् ओवर हियर, सो दिस इज सवर्णदीर्घ। अनेन प्रकारेण दैत्यारिः, अद्यासीत् एतानि सवर्णदीर्घस्य उदाहरणानि। हिमालयः, कार्यालयः, अद्यागतः इति सर्वाणि शास्त्ररूपेण तु ओमाङ्गोश्च इति पररूपसन्धेः उदाहरणानि। इत्यस्मिन् सन्दर्भे एव केचन शास्त्रविषयाः अस्मिन् लेखे अग्रे चर्चिताः सन्ति। तत्र आदौ उच्यते पररूपसन्धिः ओमाङ्गोश्च इति सूत्रेण भवति, सवर्णदीर्घसन्धिः अकस्सवर्णे दीर्घः इति सूत्रेण भवति, ओमाङ्गोश्च इति पूर्वं सूत्रम्, अकस्सवर्णे दीर्घः इति परं सूत्रम् अनन्तरम् आगच्छति। सो द जनरल रूल इज दैट when you have two conflicting sutras trying to appear at the same time, we prefer the one that occurs later in the sutra krama in ashtadhyayi. So vipratishedhe param karyam iti tatra नियमः विद्यते, इति तत्र सिद्धान्तः विद्यते, इति तत्र परिभाषा विद्यते। अनया परिभाषया विप्रतिषेधे परं कार्यम् इति परिभाषया परसूत्रस्यैव प्राधान्येन प्रयोगः क्रियते। अतः देव प्लस आलय इत्यस्मिन् स्थले अकस्सवर्णे दीर्घः तथा च ओमाङ्गोश्च इत्येतयोः युगपत् प्राप्तौ परत्वात् अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः एव प्रवर्तेत। परन्तु आङ् इति प्रतिपदम् इत्युक्ते शब्दं स्वीकृत्य ओमाङ्गोश्च इति विधिः उक्तः अस्ति। एतादृशस्य शब्दस्य निर्देशं कृत्वा यत्र कश्चन विधिः उच्यते, सः विधिः बलवान् अस्ति अस्यां स्थितौ, यत्र द्वयोः सूत्रयोः मध्ये एकं सूत्रं प्रतिपदोक्तविधिं वदति, तत्र नित्यं प्रतिपदोक्त विधेः एव प्राधान्येन ग्रहणं करणीयम्। दिस रूल इज मोर पावरफुल देन विप्रतिषेधे परं कार्यम्। अतः अत्र सवर्णदीर्घं बाधित्वा पररूपमेव भवति। अस्मिन्नेव सन्दर्भे कैयटेन ओमाङ्गोश्च इति सूत्रे प्रतिपदविधेः बलत्वात्, so the omangoshcha is the pratipada vidhi, it is more powerful. So even though akasavarne dirgha is a paravidhi that gets blocked, so pratipada vidhehe balavatvat परः अपि सवर्णदीर्घः बाध्यते इति तत्र ओमाङ्गोश्च इत्यस्मिन् सूत्रे कैयटेन स्पष्टीकृतमस्ति। किञ्च आङ् उपसर्गस्य विषये सर्वत्रैव अकस्सवर्णे दीर्घः तथा ओमाङ्गोश्च इत्येतयोः समानस्थले प्रसक्तिः अस्ति इत्यपि नास्ति। अस्माभिः पूर्वम् उदाहरणानि दृष्टानि, शिव एहि तत्र अकस्सवर्णे दीर्घः इत्यस्य प्रसक्तिः नासीत्। अत्रापि ओमाङ्गोश्च इत्यत्र बालमनोरमायाम् अन्यदुदाहरणं दत्तमस्ति। भाष्ये इत्युक्ते भाष्यकारेण किमुच्यते, आ प्लस् ऋष्यात्,
सो आङ् उपसर्गपूर्वकः रु इति शब्दः रुष्यात् इति रूपम्, आङ् उपसर्गपूर्वकं रुष्यात् इति रूपं, तत्र गुणैकादेशे कृते अर्ष्यात् इति सिद्ध्यति। तत्र अद्य प्लस अर्षात् अस्मिन् स्थले यदि सवर्णदीर्घः क्रियेत तर्हि अद्यार्षात् इति अनुचितं रूपं भवेत्। अत्र पररूपे कृते एव अद्यर्षात् इति सम्यक् रूपं सिद्ध्यति। So two things. First, Akassavarne Dirghaha and Omangoscha not always give the same form. Like Devalaya, Vidyalaya were trivial cases. But you see certain specific examples quoted in the Bhasha where Arshat, this particular word, when it occurs after Adya plus Arshat ityatra Savarna Dirghaha kriyate paratvat, no chet Adhnyanavashat. Savarna Dirghaha kriyate chet tatra anishtam rupam siddhyati. And therefore, when there is a competition between Akassavarne Dirgha and Omangoscha, we always have to choose Omangoscha. So this is the first thing. Second is Omangoscha is not always related to or in competition with Akassavarne Dirgha. Omangoscha also has competition with Vruddhirechi. We saw earlier in examples like Shiva Ehi and so on. So Omangoscha has its own level of applicability. It has its own domain of operations. अतः यत्र ओमाङ्गोष इत्यस्य प्रसक्तिः भवितुमर्हति तत्र अवश्यं प्रतिपदोक्तविधित्वात् तस्यैव प्राधान्येन प्रयोगः करणीयः। अतः शास्त्ररूपेण शास्त्रस्य दृष्ट्या चिन्तयामश्चेत् अत्र देवालय इत्यत्र अपि ओमाङ्गोश्च इति पररूपसन्धिः एव उचितम् उत्तरम्, अत्र सवर्णदीर्घा न भवेत् इति आशयः। But now, because this particular Savarna Dirgha is so widely spread, I mean, for example, if you tell somebody that Devasya Alaya, Deva plus Alaya is Pararupa, they will probably think you don't know grammar. So this incorrect belief that this is a Savarna Dirgha is so widely spread that Vaiyakarnas, they finally give up and they say prayoga sharanaha vaiyakaranaha. If a prayoga says, or if the general opinion, even the shishtas tend to believe that there is a savarna dirgha over here, let's try to justify the savarna dirgha somehow. So at the back of our mind we know it is omangosha pararupam, but then let's try to justify a savarna dirgha. तत्र पदमञ्जर्यामपि ओमाङ्गोश्च इत्यत्र अद्य आगत इत्यत्र सवर्णदीर्घेनैव रूपं सिद्ध्यति इति उक्तमस्ति। अतः शास्त्रग्रन्थेषु अपि the books that we refer as some important commentaries, in such commentaries also we have savarna dirgha as a reference for adya agata and so on. अतः वैयाकरणैः अपि सवर्णदीर्घस्यैव साधुत्वं प्रतिपादयितुं कश्चन यत्नः कृतः अस्ति. So they try to come up with some innovative ideas somehow by which देवस्य आलयः देवालयः can be justified as a सवर्णदीर्घ. तत्र प्रामुख्येन द्वे समाधाने दीयते. Two different ways are given to explain this particular सवर्णदीर्घ. So तत्र प्रथमं समाधानं किं? शुद्धे आङ्गी सवर्णदीर्घः सम्प्रमुग्धे आङ्गी पररूपम् इति प्रथमं समाधानं। द्वितीयं समाधानं किं? स्वरभेदे पररूपम् अन्यत्र सवर्णदीर्घः इति द्वितीयं समाधानम्। एतादृशम् एतयोः विषये इदानीं विस्तरेण पश्यामः, परन्तु एतादृशं तत्र समाधानद्वयं दत्तमस्ति। केन दत्तमस्ति? सो अ ग्रेट ग्रामेरियन चंद्रशेखर भट्ट महाभागाः एते महान्तः वैयाकरणाः एतैः तत्र सम्भाषण संदेशे एव 2011 जुलै इत्यत्र देवालयः इत्यादौ सवर्णदीर्घः अस्ति वा इत्यस्मिन् विषये लेखः प्रदर्शितः आसीत्.
So I have the link of that article right on the slide over here. Please feel free to look at that write up. The write up is pretty complex. There are lots of interesting aspects there in that write up, but only two important things from that write up have been collected in your Bhasha Paka lesson for explaining the justification or for giving the justification of Akassavarane Dirghaha in the Devalaya and other words. Tatra prathamam samadhanam kim? शुद्धे आंगी सवर्ण दीर्घः संप्रमुग्धे आंगी पररूपम. कः अर्थः? यत्र आंग इति उपसर्गस्य आदौ किंचित परिवर्तनं भवति. सो शिव प्लस ए हि तत्र किमस्ति, यद्यपि आंग इति उपसर्गः अस्ति तथापि तस्य परिवर्तनं कृतमस्ति. ए इति तत्र श्रूयते किल. एतादृशं संप्रमुग्ध मीन्स परिवर्तितं, not physically visible over there, transformed. तादृशः संप्रमुग्धः आङ् इति उपसर्गः अस्ति चेत् पररूपं करणीयम्. परन्तु शुद्धः अनट्रान्स्फॉर्म्ड आङ् इति अस्ति. यथा देवस्य आलयः, यु क्लियर्ली हियर द आङ्, तत्र सवर्णदीर्घः करणीयः. अतः प्रथमं समाधानं किं? शुद्धे आङ्गी सवर्णदीर्घः, संप्रमुग्धे आङ्गी पररूपम्. ओमाङ्गोश्च इति सूत्रस्य प्रयोगः तत्र करणीयः यत्र आङ् इत्यस्य आदौ अन्यत् परिवर्तनं कृतमस्ति. So this is all put forth by the scholar Chandrasekhara Bhatta Mahabhagaha. This is what he thinks is the right way of approaching this problem, and then he gives his own explanations further. We will read all those over here. सो अत्र ओमाङ्गोश्च इति सूत्रस्य प्रयोगः तदा एव करणीयः, तत्र एव भवति यत्र आङ् इत्यस्य आदौ अन्यत् परिवर्तनं कृतं दृश्यते. यथा शिव प्लस एहि इत्यत्र आङ् इति आ न श्रूयते, परन्तु तत्र एकारादेशः कृतः अस्ति. एतादृशं परिवर्तनं यत्र कृतमस्ति तत्र ओमाङ्गोश्च इति सूत्रं प्रयोक्तव्यम्. परन्तु यदि आङ् इति शब्दः अविकृतः, नाट् ट्रान्स्फार्म्ड, शुद्धरूपेण तादृशः परिवर्तनं विना निर्दिष्टः अस्ति, तर्हि सवर्णदीर्घः एव करणीयः. Now, why does he think that this is the right way of differentiating between the Savarna Dirgha and Pararupa? किमर्थम इति चेत यदि शुद्धे आंग शब्दे परे सवर्ण दीर्घं बाधित्वा यदि तत्र पररूपमेव स्यात्, तर्हि तादृशः निर्देशः कस्मिंश्चित् ग्रन्थे तु अवश्यं स्यात्. अथवा प्राथम्येन तादृशमेव उदाहरणं तत्र उक्तं स्यात्. ग्रन्थेषु बहुषु ग्रन्थेषु ओमाङ्गोश्च इति सूत्रस्य तानि एव उदाहरणानि सन्ति यत्र आ इत्यस्य आदौ किञ्चित् परिवर्तनं कृतं दृश्यते. So all those writers of these books are scholars. They would have definitely understood it. Why did not they give a simple example like Devalaya or Agachati or Agata and so on? Why did they only give complex examples like Ehi and Onkhate and Arshyat and so on? अतः तत्र कस्मिन्नपि ग्रन्थे शुद्धस्य आङ् शब्दस्य विषये लैक् आलय और आगच्छति ओमाङ्गोश्च इति सूत्रं नैव उदाहृतं दृश्यते. संप्रमुग्धः इत्युक्ते परिवर्तितः आनुपूर्वी एक्साक्ट् आ इति अश्रूयमाणः आङ् शब्दः यत्र विद्यते तस्यैव तस्मिन् सूत्रे उदाहरणानि दत्तानि सन्ति. अतः purely because of the way Granthas have given the examples, ओमाङ्गोश्च इति सूत्रस्य सम्प्रमुग्धे आङ् शब्दस्य विषये एव प्रयोगः, अन्यत्र शुद्ध आङ् शब्दस्य विषये तु सवर्णदीर्घस्यैव प्रयोगः इति प्रथमं समाधानम्. So what is the first suggestion, first approach of justifying Akassavarne Dirghaha? We say that if you hear a pure verbatim, untransformed, unadulterated A, you use Akassavarne Dirghaha, otherwise you use the Om Angoscha and do the Pararupam.
द्वितीयं समाधानं किम्? स्वरभेदे पररूपम् अन्यत्र सवर्णदीर्घः। कः अर्थः? अत्र अकस्सवर्णे दीर्घः तथा ओमाङ्गोश्च इत्येतयोः यत्र युगपत् प्राप्तिः अस्ति, तत्र द्वयोः अपि सूत्रयोः प्रयोगेण यः अन्तिमः आकारः विद्यते. So anyway you will get the same form devalaya. The question is that akara, whether it is obtained by savarna dirgha or whether it is obtained by say pararupa, is there a difference in the pronunciation? अंतिम रूपस्य उदात्तादि स्वरे भेदः अस्ति वा? So many of you might not be knowing this, but in Ashtadhyayi, not just the rules of creation of words are encoded, but also the rules of pronunciation of the words are encoded. Kasya shabdasya uchcharane kaha udattah swaraha, kaha anudattah swaraha, kaha swaritah swaraha, kaha cha ekashrutihi इति सर्वं तत्र सूत्ररूपेण उक्तं वर्तते. अतः सवर्णदीर्घं कृत्वा यत्र आकारः भवति तस्य कः स्वरः इति निर्दिष्टमस्ति. पररूपं कृत्वा यः वर्णः तत्र सिद्ध्यते तस्य कीदृशः स्वरः भवेत् इति अपि तत्र निर्दिष्टमस्ति. एतादृशस्य स्वरस्य भेदः तत्र यदि विद्यते, one thing tells anudatta, other thing tells udatta, and so on, then you can use the pararupa which is given by Omangusha. But if the swara is also same, then you use the savarna dirgha. Ataha यदि उदात्तादि स्वरे भेदः अस्ति तर्हि ओमाङ्गोष इति रूपं प्रवर्तते. यदि तादृशः भेदः नास्ति तर्हि सवर्णदीर्घः भवति. किम् उदाहरणम्? So this is the example quoted in the bhashya. Adya plus arshat इत्यत्र savarna dirghe krute, when you do the savarna dirgha, the ekadesha which is a, it is udatta. But if you do a pararupa, so a plus a giving an a, it is anudatta. Now we do not want to go into details of why one is udatta, why other is anudatta. That's out of our scope. Parantu tatra kashana swara bhedaha vidyate iti jneyam. अनेन प्रकारेण अत्र स्वरस्य भेदः भवति. अतः अत्र ओमाङ्गोश्च इति सूत्रम् अकस्सवर्णे दीर्घा इत्येतं सूत्रं बाधित्वा प्रवर्तते. परन्तु असम्प्रमुग्धे टाइपिंग मिस्टेक अपरिवर्तिते इति अर्थः. अपरिवर्तिते आङ् शब्दे परे तादृशः स्वरभेदः नास्ति. अतः तत्र ओमाङ्गोश्च इत्यस्य अपेक्षया अकस्सवर्णे दीर्घः इत्येव प्रवर्तते. So he has actually given two samadhanas, both of them lead to the same conclusion. So essentially, what do we want? We want Devalaya to be justified as the Savarna Dirgha. We want Himalaya, Adya Agataha, Vidyalaya, all these to be justified as Savarna Dirgha. So he provides us two approaches, two methods, two justifications. One being the distinction between the Sampramugdha Ang and Asampramugdha Ang, whereas the second simply being the difference between the Swaras. You follow any approach, eventually you will get the same conclusion. Tatra Swarabhedaha yatra nasti tatra अपरिवर्तितः आंग वर्तते. स्वरभेदः यत्र अस्ति तत्र परिवर्तितः आंग अस्ति. अनेन प्रकारेण यत्र परिवर्तितः आंग शिव एहि अद्य अर्षात् एंड सो ऑन तत्र पररूपं कर्तव्यम्. यत्र परिवर्तितः आङ् नास्ति, सम्प्रमुग्धः आङ् नास्ति, तत्र तु अवश्यमेव सवर्णदीर्घं कृत्वा उचितं रूपं सिद्ध्यति. अतः तत्र सवर्णदीर्घः अपि भवितुम् अर्हति. अनेन प्रकारेण एताभ्यां द्वाभ्यां प्रकाराभ्यां देवालयः, विद्यालयः, हिमालयः, अद्यागतः इत्यादिषु सर्वेषु शब्देषु सवर्णदीर्घः समाधातुं शक्यः. So technically you still say it is pararupa by omangosha because you are specifically going by the sutras. But it is very much possible to justify the savarna dirgha
which means that if you say this is Savarna Dirgha, nobody is going to object. Or if somebody objects, these are the explanations that can be given to them. And these are not derived by us, these are created and certified by one of the greatest grammarians alive. So we can always rely on these spashtikaranas, these explanations, and consider them to be at par with the other siddhantas present in, say, Tattvabodhini or Siddhanta Kaumudi or Kashika and so on. अनेन प्रकारेण अत्र अनयोः लेखयोः मिलित्वा देवालयः इत्यत्र सवर्णदीर्घता कथम् इत्यस्य समाधानं कृतमस्ति। अत्रैव भवतां पुस्तके विद्यमानौ सप्तत्रिंशदधिकशततमाष्टात्रिंशदधिकशततमौ द्वौ अपि पाठौ समाप्तौ, किञ्च अत्र सन्धिप्रकरणम् इति प्रकरणम् अपि समाप्तम्. So there is one question over here. How do we identify whether it is a or ang? So in the examples that are given over here, it's always ang. A is not an upasarga. Ang is an upasarga. So anytime you use it in form of an upasarga, basically say ang. अत्र कश्चन प्रश्नः अस्ति, निर्गतः रोगः यस्मात् सः इत्यत्र सन्धिकार्यं कंपल्सरी अस्ति उत निहि प्लस रोगः इति वक्तुं शक्यते? नो, यू कैनॉट राइट निहि प्लस रोगः. किमर्थं? संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे. सो समासः अस्ति चेत् संहिता नित्या, संहिता अस्ति चेत् सन्धिः अवश्यं भवति. So simply writing nihirasaha or nihirogaha is not correct. This is the only acceptable form, niroga iti.